हरि ओम। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनुञ्च प्रणमामि पुनः पुनः। उपस्थिताः समेऽपि श्रोतारः आचार्याः अस्य गणस्य संरक्षकाः संयोजकाः अन्ये अन्ये च ये येन केन रूपेण संयुक्ताः अस्मिन् गणे अहं समेषाम् अद्य पुनः हृदयेन स्वागतं करोमि। बहुकालानन्तरं मासद्वयानन्तरं मासत्रयानन्तरं वा अद्य अहं पुनः वाक्यपदीयस्य ब्रह्मकाण्डं पाठयितुं भवतां समेषां पुरतः उपस्थितोऽस्मि। इतः पूर्वं यासां कारिकाणां व्याख्यानं जातं ताः कारिकाः विहाय अवशिष्टाः याः कारिकाः तासां कारिकाणां व्याख्यानमहं करिष्यामि यथामति। तत्र क्रमप्राप्तकारिका विद्यते चतुष्षष्ठिकारिका इति। अतः अहं तस्याः कारिकायाः व्याख्यानं करोमि भर्तृहरिरीत्या। तत्र भवन्तः यथा जानन्ति यद् न्यायनये गुणक्रियाश्रयौ द्रव्यमिति गुणाश्रयः क्रियाश्रयो वा द्रव्यं भवतीति नैयायिकानां मतं वर्तते। तत्र द्रव्यं स्वतः प्रकर्षाप्रकर्ष रहितं भवति। तस्य द्रव्यस्य प्रकर्ष हेतुः अन्यः कश्चन गुणः भवति अस्मन् मते। अस्मन् मते द्रव्यस्य इदं लक्षणं नास्ति यद् क्रियाश्रयो द्रव्यं गुणाश्रयो वा द्रव्यम् इदं लक्षणं न वर्तते, किन्तु लक्षणान्तरमस्ति। तदेव प्रतिपादयितुं तदेव ध्वनयितुम् इयं कारिका अत्र लिखिता वर्तते। कारिका वर्तते गुणः प्रकर्ष हेतुः यः स्वातन्त्र्येणोपदिश्यते तस्याश्रितात् गुणादेव प्रकृष्टत्वं प्रतीयते। कारिकायाः अन्वयः एवं भूतः वर्तते। प्रकर्ष हेतुः यः गुणः, प्रकर्ष हेतुः यः गुणः स्वातन्त्र्येण उपदिश्यते तस्य प्रकृष्टत्वम् आश्रितात् गुणाद् एव प्रतीयते इति। अयमन्वयः अस्याः कारिकायाः। तत्र इदानीं शब्दार्थं वदामि यद् अन्वयरीत्या प्रकर्ष हेतुः यः गुणः, यः गुणः प्रकर्ष हेतुः। यथा घटः इति द्रव्यं वर्तते। सामान्यतया घटः इति उच्चार्यमाणे नेदं ज्ञायते यद् अयं घटः मृत्तिकायाः घटः, रजतस्य घटः अथवा स्वर्णस्य घटः। सामान्यतया अयं घटः कश्चन जनः अपि यदि अयं घटः घटोऽयं वर्तते इति उच्चार्यते या घटमहं जानामि इति यदि कश्चन जनः वदति तदा तं घटं श्रुत्वा नेदं ज्ञातुं शक्नुमः यद् यः जनः घटं जानाति सः घटः मृत्तिकायाः वर्तते, रजतस्य वर्तते, स्वर्णस्य वा वर्तते। अतः सामान्यतया उच्चार्यमाणं यद् घटपदं विद्यते तेन घटेन न ज्ञातुं शक्यते किन्तु अर्थात स्वतः
घटरूपं यद द्रव्यं स्वतः प्रकर्ष अप्रकर्षहीनं वर्तते, किन्तु तत्रैव यदा शुक्लो घटः इति नीलो घटः इत्यादौ वा शुक्लो घटः नीलो घटः इत्यादि वाक्यानाम् उच्चारणं क्रियते, तदा सः शुक्लरूपः गुणः सः नीलरूपः गुणः घटादिद्रव्य आश्रिततया विशेषणतया वा प्रयुज्यमानः भवति, शुक्लः नीलो वा। इदानीं शुक्लः घटः इत्युच्यमाने शुक्लगुणेन शुक्ल इति विशेषणेन घटे उत्कर्षत्वं भवति, अर्थात अन्यः यः कश्चन घटः तद् घटापेक्षया अयं घटः शुक्लः, अतः अन्य घटापेक्षया घटे अस्मिन् शुक्लत्वम् आविर्भूतं भवति या शुक्लत्वं प्रतीयते। तदेव कथयति गुणः प्रकर्ष हेतु यः स्वातंत्रेण उपदिश्यते। गुणः प्रकर्ष हेतु यः इदानीं स्वातंत्रेण उपदिश्यते इत्यस्य इदं तात्पर्यं यद् शुक्लः घटः इत्युच्यमाने घटान्तरापेक्षया शुक्ल विशिष्टस्य घटस्य किंचित् वैलक्षण्यं भासते। सामान्य घटापेक्षया नील विशिष्टः यः घटः तस्य घटस्य किंचित् वैलक्षण्यं भवति, किन्तु यदा एवं उच्यते यद् शुक्ल रजत घटः शुक्ल रजत घटः इति रजत शुक्लः घटः इति वा तत्र रजत शुक्लः घटः इति इत्यादौ यदा प्रयुज्यते तदा मृत्तिकायाः मृद्घटे यः नीलः गुणः अथवा मृद्घटे यः शुक्लः गुणः तद्गुणापेक्षया रजतनिष्ठं यत् शुक्लत्वं तस्मिन् शुक्लत्वे किंचित् वैलक्षण्यम्, अर्थात सामान्य घटनिष्ठं यत् शुक्लत्वम् अथवा घटनिष्ठः यः शुक्लगुणः तद् शुक्लगुणापेक्षया रजतनिष्ठः यः शुक्लगुणः सः शुक्लः तदपेक्षया आधिक्येन चाकचिक्येन वा प्रतीयते, अर्थात तदपेक्षया तस्य शुक्लत्वम् आधिक्यं भवति। एवं सति मृद्घटनिष्ठः यः शुक्लः रजतघटनिष्ठः यः शुक्लः गुणः उभयत्र वर्तते, उभयत्र शुक्लः गुणः, किन्तु रजतनिष्ठः यः गुणः रजतनिष्ठः यः शुक्लगुणः तस्मिन् या शुक्लता तस्यां शुक्लतायां या तस्मिन् शुक्लत्वे मृद्घटनिष्ठं यत् शुक्लत्वं तदपेक्षया वैलक्षण्यमस्ति, प्रकर्षत्वमस्ति। तस्य प्रकर्षत्वस्य कारणं किम्? तदेव कथयति गुणः प्रकर्ष हेतुः यः स्वातंत्रेण उपदिश्यते तस्याश्रितात् गुणादेव प्रकृष्टत्वं प्रतीयते इति उत्तरं वर्तते। तस्याश्रितात् गुणादेव अर्थात मृद्घटनिष्ठः यः शुक्लः रजतघटनिष्ठः यः शुक्लः उभयत्र शुक्लः यद्यपि गुणः तथापि मृद्घटनिष्ठः यः शुक्लः तदपेक्षया रजतघटनिष्ठः यः शुक्लः तस्मिन् शुक्लत्वे यद् प्रकृष्टत्वमस्ति तस्य प्रकृष्टत्वस्य कारणं तन्निष्ठः धर्मः एव। एवं सति मात्र यदि द्रव्याश्रितः एव गुणः क्रियाश्रितः एव
वा यदि गुणः एवं स्वीक्रियते, यदि द्रव्याश्रितः एव गुणः स्वस्मिन् गुणे प्रकर्षत्वम् अप्रकर्षत्वं प्रकृष्टत्वम् अप्रकृष्टत्वं वा कश्चन धर्मः न स्वीक्रियते चेत् तदा रजतघटनिष्ठ शुक्लत्वापेक्षया मृदघटनिष्ठ शुक्लत्वस्य यदन्यूनत्वं प्रतीयते तदन्यूनत्वस्य निर्णयः नैव भवितुं शक्नोति। अतः अवश्यमेव तन्निष्ठः कश्चन धर्मः स्वीकर्तव्यः, येन धर्मेण मृदघटनिष्ठ शुक्लापेक्षया रजतघटनिष्ठ शुक्लत्वस्य वैलक्षण्यं स्यात्। रजतघटनिष्ठ शुक्लत्वापेक्षया स्वर्णघटनिष्ठ शुक्लत्वस्य शुक्लतमत्वं वा स्यात्, अतः तदपेक्षयापि वैलक्षण्यं स्यात्। तदेव कथयति शुक्लगुणाद् तस्याश्रिताद् गुणादेव प्रकृष्टत्वं प्रतीयते। तस्याश्रितात् तस्य रजत घटादिवृत्ति शुक्लादि गुणस्य जलादेः शुक्ल गुणाद् उत्तमत्वं प्रतीयते आश्रितात् स्वनिष्ठात् गुणात् इति कारिकार्थः विद्यते। इदानीम् अस्याः कारिकायाः निष्कर्षः कः भवति? अनया कारिकया भर्तृहरिः किं प्रतिपादयितुम् इच्छति, किम् उपदिशति, किम् उपदेष्टुम् इच्छति इति अवश्यमेव वक्तव्यमिति मत्वा अस्याः कारिकायाः इदानीं निष्कर्षं वदामि यत् तात्पर्यम् इदं विद्यते यद् स्वतः द्रव्यं किं भवति, द्रव्यं किं भवति अस्मन् मते, तर्हि अस्मन् मते द्रव्यमस्ति स्वतः प्रकर्षरहितम् अव्यावृतस्वरूपं निमित्तान्तरेण व्यावर्त्य प्राधान्येन व्यपदिश्यमानं हि द्रव्यम्। इदमस्ति द्रव्यम् अस्मन् मते स्वतः प्रकर्षरहितम् अव्यावृतस्वरूपं निमित्तान्तरेण व्यावर्त्य प्राधान्येन व्यपदिश्यमानं हि द्रव्यम्। अत्र अस्ति किञ्चित् रहस्यं यद् प्राधान्येन व्यपदिश्यमानं हि द्रव्यम् इदं वाक्यं किमर्थं वक्ति आचार्यः? वैशेषिक मते द्रव्यस्य लक्षणं विद्यते गुणाश्रयः क्रियाश्रयो वा द्रव्यमिति। तन्मते वैशेषिक मते न्यायमते वा न्यायवैशेषिक मते द्रव्यस्य यद् लक्षणं वर्तते गुणाश्रयः क्रियाश्रयो वा, तन्मते गुणः द्रव्य प्रकर्ष हेतुः वर्तते परतंत्रश्च। अर्थात तन्मते गुणः गुणी आश्रितः एव इति तेषां सिद्धान्तः। तर्कभाषायां बहुधा आगतम् इदं वाक्यं गुणः गुणी आश्रितः एव। अर्थात तन्मते गुणस्य स्वातन्त्र्येण सत्ता न भवति। सर्वदा गुणः द्रव्यापेक्षया अथवा परतन्त्रः भवति, गुणी आश्रितः एव भवति। गुणी तत्र विद्यते द्रव्यम्, अर्थात द्रव्याश्रितः एव भवति। अथ च गुणः द्रव्य प्रकर्ष हेतुः भवति। तन्मते गुणः द्रव्य प्रकर्ष हेतुः स्वतः प्रकर्ष हेतुः न भवति। स्वनिष्ठं यत् प्रकर्षत्वं तत्प्रकर्षत्वं तन्मते गुणे न किंचित् भवति इति। अथ च व्याकरण मते भेद्यं द्रव्यं भेदको गुणः। द्रव्यं भवति भेद्यं, गुणः भवति भेदकम् इति। किन्तु गुणः अपि स्वातन्त्र्येण गुणस्यापि यदा स्वातन्त्र्येण उपदेशः प्रयोगः वाक्ये भवति
तदा गुणः अपि कश्चन अवश्यमेव धर्मः येन धर्मेण सह स्वप्रकर्षत्वं द्योतयति। तन्मते गुणः द्रव्यप्रकर्ष हेतुः एव अथ च सर्वदा परतन्त्रः एव, किन्तु अस्मन् मते गुणः सर्वदा परतन्त्रः न भवति, स्वतन्त्रः अपि भवति। अथ च स्वप्रकृष्टत्वमपि द्योतयति। यथा उदाहरणे दत्तं मया यद् मृन्घटः मृत्तिकायाः घटः, रजतघटः, स्वर्णघटः। सामान्यतया यदि अयं घटः अथवा सामान्यतया कश्चन जनः वदति घटं जानामि, तत्र घटं जानामि इति वाक्यं श्रुत्वा अन्यः यः कश्चन जनः, सः जनः इदं न निर्णेतुं शक्नोति यद् अयं जनः मृद्घटं जानाति, मृत्तिकायाः घटं जानाति, रजतस्य घटं जानाति, स्वर्णस्य वा घटं जानाति। यतोहि तत्र घट सामान्यस्य उच्चारणं कृतं वर्तते तस्मिन् वाक्ये। किन्तु तत्र यदा विशेषणं द्रियते शुक्लो घटः इति, शुक्लं घटम् अहं जानामि इति, शुक्लघटम् अथवा शुक्लघटम् अहं जानामि इति यदा एतद् वाक्यस्य प्रयोगः भवति तदा घटद्रव्यस्य प्रकर्षहेतुः यः गुणः, शुक्लं घटं जानामि शुक्लघटं वा जानामि इत्यत्र घटरूपस्य द्रव्यस्य प्रकर्षहेतुः कः गुणः तत्र वद्यते, शुक्लः इति गुणः। सः गुणः अपि यदा शुक्लतरं रूपं रजतघटे, तस्यैव शुक्लस्य रजतघटे शुक्लतरं रूपम् इति प्राधान्येन प्रयुज्यते, प्राधान्येन प्रयोगः भवति वा, प्राधान्यतया प्रयोगः भवति वाक्यस्य यदा, तदा रजतघटे यद् शुक्लतरत्वं विद्यते तस्मिन् शुक्लतरत्वे मृद्घटनिष्ठ शुक्लत्वापेक्षया उत्कृष्टत्वम् अस्ति, प्रकर्षत्वम् अस्ति। तस्य शुक्लगुणापेक्षया मृत्तिकायाः यः घटः तद्घटनिष्ठः यः शुक्लगुणः, तद् शुक्लगुणापेक्षया रजतघटे यद् शुक्लतरत्वं प्रतीयते तत्तु शुक्लतरत्वं पूर्वशुक्लापेक्षया उत्कृष्टत्वम् अस्ति, या तस्मिन् शुक्लतरत्वे उत्कृष्टत्वम् अस्ति। तस्य उत्कर्षस्य तस्य प्रकर्षस्य हेतुः कः? यतोहि तन्मते गुणः गुणी आश्रितः एव, शुक्लरूपः गुणः सर्वदा परतन्त्रः, द्रव्याधीनः एव, द्रव्यनिष्ठः एव गुणः। अतः स्वतः गुणः स्वप्रकर्षस्य हेतुः न भवति, द्रव्यप्रकर्ष हेतुः भवति। तत्र शुक्लतरत्वम् इत्यत्र मृद्घटनिष्ठ शुक्लत्वापेक्षया यद् शुक्लतरत्वं रजतघटे प्रतीयते तत् शुक्लतरत्वस्य पूर्वशुक्लापेक्षया अस्मिन् शुक्लतरत्वे यत् प्रकृष्टत्वम् अस्ति तस्य प्रकृष्टत्वस्य हेतुः कः? अवश्यमेव हेतुः कथनीयः। अतः तदेव भर्तृहरिः प्रतिपादयति यद् स्वातन्त्र्येणोपदिश्यते, प्राधान्यात् यदा विशेषभूतस्य तस्य गुणस्य रूपस्य वा पटादिनिष्ठ शुक्लगुणादि पटादिगुणेभ्यः प्रकृष्टत्वं स्वनिष्ठ शुक्लतरत्वादि गुणादेव गम्यते। कदा? यदा स्वातन्त्र्येण उपदिश्यते। इति रजतघटद्रव्यस्य प्रकर्ष हेतुः
रजत घट द्रव्यस्य प्रकर्ष हेतु शुक्ल रूपम यथा गुणः तथा शुक्ल रूपस्यापि प्रकर्ष हेतु शुक्ल तरत्वमिति। एवं सति शुक्ल तरत्वमपि शुक्ल रूपस्यापि भेदकत्वात् धर्मान्तरं सिद्ध्यति। एवं रीत्या अस्मन् मते भेदको गुणः भेद्यं च द्रव्यं यतः शुक्लतरत्वमपि भेदको भवति अतः अस्मन् मते शुक्लतरत्वमपि गुणः इति। यतः तत्र धर्मान्तरं भवति भेदकं भवति मृदघटापेक्षया रजतघटस्य मृदघटात् रजतघटं भिद्यते शुक्लतरत्वेन शुक्लतरत्वकारणेन अतः अयमपि गुणः इति। एवमेव तत् पुनः अयं निष्कर्षः यद् कश्चनपि जनः सामान्यतया यदा घटः इति शब्दस्य उच्चारणं क्रियते तदा तत्र यथा पुनः पुनः अहं वच्मि यद् अव्यावृतस्वरूपं भवति घटद्रव्यमात्रं प्रतीयते किन्तु घटद्रव्यस्य यदा नीलघटादितः व्यावृत्तये सामान्य घटद्रव्यस्य नीलघटादितः व्यावृत्तये यदा शुक्लः घटः शुक्लरूपमिति विशेषणम् उपादीयते तदा तस्य नीलादितः व्यावर्तकत्वात् गुणत्वं भवतीति। यदा तु रजतघटादिनिष्ठ शुक्लरूपस्य पटादिनिष्ठ शुक्लरूपात् गुणत्वं पटादिनिष्ठ शुक्लरूपतः व्यावर्तकत्वाद् गुणत्वं रूपस्य तु ततः प्राधान्यत्वाद् द्रव्यरूपत्वं प्रतिपद्यते। तात्पर्यमिदमस्ति यद् अस्मन् मते यद् यः भेदकः सः एव गुणः यच्च भेद्यं तदेव द्रव्यं। गुणाश्रयः क्रियाश्रयो वा द्रव्यम् इदमेव लक्षणम् अस्मन् मते नास्ति किन्तु भेदकः गुणः भेद्यं द्रव्यम् इत्येव लक्षणम् अयमेव वैयाकरणसमयः इदमेव प्रतिपादयितुम् इयं कारिका लिखिता वर्तते। गुणः प्रकर्ष हेतु यः स्वातन्त्र्येणोपदिश्यते तस्याश्रितात् गुणादेव प्रकृष्टत्वं प्रतीयते। द्वितीया कारिका वर्तते तस्या विधेय भावेन यः शब्दः समवस्थितः तस्यापि उच्चारणे रूपम् अन्यत् तस्मात् विविच्यते। कारिकायाः अन्वयः विद्यते तस्य विधेय भावेन समवस्थितः यः शब्दः तस्य उच्चारणे अपि तस्मात् अन्यत् रूपं विविच्यते। इतः पूर्वम् एका कारिका आगता आसीत् यया कारिकया माध्यमेन विवेचनं कृतं यद् अगनेर्ढक् इत्यत्र यः अग्निशब्दः सः सूत्रस्थ अग्निशब्दः आग्नेयम् इत्यत्र यः अग्निशब्दः लक्ष्यस्थ प्रयोगस्थः अग्निशब्दः सूत्रस्थः यः अग्निशब्दः सः लक्ष्यस्थ अग्निशब्दस्यैव बोधकः। अतः लक्ष्यस्थः यः अग्निशब्दः तेनैव शब्देन ढक् प्रत्ययः भवति। स्वरूपबोधकत्वेन उच्चरितः यः अग्निशब्दः सूत्रे सः कार्यभाक् न भवति इति एका कारिका आगता आसीत्। तस्यैव इदानीं या तं विषयमेव दृढयति इदानीं यद् तस्य
अर्थात अगनेर ढक इत्यादि विधि सूत्रस्थ अग्नि शब्दादेः अविधेय भावेन अविधेयन बोध्य संगित्वेन अविधेय भावेन बोध्यत्वेन संगित्वेन समवस्थितः व्यवस्थितः यह शब्दः कः प्रयोग घटकः प्रयोग घटकः अथ च सूत्रस्थ घटकः उभयोः शब्दयोः समानानुपूर्विकत्वेन स्वरूपस्य प्रयोगस्थस्य उच्चारणे अपि अर्थबोधनाय उच्चारण परतंत्रत्वेपि समाने समानत्वम अर्थात तुल्यत्वम द्विविधम आगतम सूत्रस्थः यः अग्निशब्दः तन्निष्ठाया आनुपूर्वी तदानुपूर्वी समानानुपूर्विकत्वं विद्यते सूत्रस्थ लक्ष्यस्थः यः अग्निशब्दः उभयोः शब्दयोः समानानुपूर्विकत्वं वर्तते एकं तौल्यं द्वितीयं तौल्यमस्ति सूत्रस्थः यः अग्निशब्दः सः लक्ष्यस्थ अग्निशब्दस्य बोधकः लक्ष्यस्थः यः अग्निशब्दः सः अंगाररूपार्थस्य बोधकः अतः अर्थबोधकत्वेन पारतन्त्र्यमपि उभयोः शब्दयोः समानरूपेण वर्तते इति समानत्वमस्ति उभयोः किन्तु अस्ति कश्चन भेदः यम भेदम् इदानीं प्रतिपादयति तस्यापि उच्चारणे रूपम् अन्यत् तस्माद् विविच्यते भिन्नं रूपं किमस्ति भिन्नं रूपम् अविधेय रूपं विशेषभूतम् अर्थात लक्ष्यस्थः यः अग्निशब्दः तस्मिन् अविधेयत्वं विद्यते अथ च विशेष्यत्वं विद्यते विशेष्यत्वेन अविधेयत्वेन पृथक्त्वेन ज्ञायते विधिसूत्रस्थस्य अविधानत्वमस्ति प्रकारत्वं च अस्ति अतः प्रयोगस्थस्य तु अविधेयत्वं विशेष्यत्वं च इति विमर्शः अर्थात प्रयोगस्थः यः अग्निशब्दः तस्मिन् अग्निशब्दे विशेष्यत्वमस्ति अविधेयत्वं च अस्ति लक्ष्यस्थः यः अग्निशब्दः तस्मिन् अग्निशब्दे प्रकारत्वमस्ति अविधायकत्वमस्ति या अविधानत्वमस्ति एवं सति उभयोः शब्दयोः मध्ये भेदः इदं भेदं प्रतिपादयितुमेव अमुं भेदं प्रतिपादयितुमेव इयं कारिका लिखिता वर्तते तस्याविधेयभावेन यः शब्दः समवस्थितः तस्यापि उच्चारणे रूपम् अन्यत् तस्मात् विविच्यते तात्पर्यमिदमस्ति यद् लोके यदा कश्चन जनः गाम आनय इत्यादि वाक्यस्य उच्चारणं करोति तदा विचारणीयः विषयः वर्तते यदि श्रवणेन्द्रियजन्य ज्ञान विषयः कः जातः श्रवणेन्द्रियजन्य ज्ञान विषयः जातः गाव इत्यत्र वर्णसमुदायः गकारः अकारः इत्यादयः किन्तु श्रोत्रग्राह्यः यः गवादिशब्दः तस्य आनयनं न भवति आनयनं यस्य भवति सः तस्य ज्ञानं चक्षुरेन्द्रियेण भवति शासनादिमान् अर्थः आनयनं भवति शासनादिमान् अर्थस्य अतः शब्दार्थयोः मध्ये भेदः स्पष्टः शब्दः श्रवणेन्द्रियजन्य ज्ञान विषयः अर्थः चक्षुरेन्द्रियजन्य ज्ञान विषयः एवं सति भिन्नेन्द्रियग्राह्यत्वात् शब्दार्थयोर्मध्ये भेदः शब्दः भिन्नः अर्थः भिन्नः व्याकरणे
इयं तु स्थितिः लोके भवति। लोके शब्दार्थयोर्मध्ये भेदः वर्तते। भिन्नेन्द्रियग्राह्यत्वात् इदं वक्तुं शक्नुमः। अर्थस्य प्रत्यक्षात्मकं ज्ञानं चक्षुरेन्द्रियेण भवति, शब्दस्य प्रत्यक्षात्मकं ज्ञानं श्रोत्रेन्द्रियेण भवति। उभयोः भिन्नेन्द्रियग्राह्यत्वात् भिन्नेन्द्रियजन्यज्ञानविषयत्वात् शब्दार्थयोर्मध्ये भेदः वर्तते। किन्तु व्याकरणे स्वमरूपं शब्दस्या शब्दसंज्ञा इति सूत्रबलात् शास्त्रीय संज्ञा शब्दं विहाय तुल्यान् पूर्विकयोः शब्दयोः वस्तुतः ऐक्यं वर्तते। मात्र शास्त्रीय संज्ञावाचकाः ये शब्दाः ते एव यस्मिन् अर्थे संकेतिताः तस्य अर्थस्य बोधकाः भवन्ति। अन्ये च ये शब्दाः ते शब्दाः आन्पूर्विबोधकाः एव भवन्ति। किन्तु संज्ञा संगिभावे बोधितेपि उभयोः संज्ञा संगिभावे बोधितेपि एकत्र वर्तते अविधायकत्वम्, एकत्र वर्तते अविधेयत्वञ्च। एवं सति उभयोः मध्ये अयं भेदः कल्पितः वर्तते। एवं सति व्याकरणे शब्दार्थयोः मध्ये काल्पनिकः भेदः वास्तविकः भेदः नास्ति। इदमेव तात्पर्यं विद्यते यद् शब्दः क्वचित् अविधानरूपः क्वचित् अविधेयरूपश्च भवति। शब्दः क्वचित् अविधानरूपः क्वचिच्च अविधेयरूपश्च भवति। अविधान अविधेययोः उभयोः तुल्यत्वेपि सूत्रे अग्नेर्ढक् इत्यस्मिन् सूत्रे अविधानरूपात् शब्दात् प्रयोगे अविधेयरूपः शब्दः भिद्यते। कारणं विधिसूत्रे अग्नेर्ढक् इत्यस्मिन् सूत्रे यः अग्निशब्दः उच्चरितः सः स्वरूपबोधनाय उच्चार्यमाणः। सत्यमस्ति यद् स्वरूपबोधनाय उच्चार्यमाणः कृतः वर्तते, तत्रापि प्रकारीभूतः अविधान व्यपदेशमपि लभते। प्रयोगे तु अर्थात लक्ष्ये तत्तद् व्यक्तिरूपार्थ बोधनाय उच्चार्यमाणोपि स्वरूप बोधनाय उच्चार्यमाणः प्राधान्येन वाच्यतया विवक्षितः अथ च अविधेय व्यपदेशमपि लभते। अविधेयत्व व्यवहारः अपि भवति तत्र। अतः सूत्रस्थः स्यात् अग्निशब्दः, लक्ष्यस्थः वा स्यात् अग्निशब्दः, उभयोः उच्चारणपरतन्त्रत्वं विद्यते। अतः उभयोः उच्चारणपरतन्त्रत्वे समानेपि विधिसूत्रे स्वरूपपरत्वेन अर्थात अग्नेर्ढक् इत्यस्मिन् सूत्रे अग्निशब्दः स्वरूपपरत्वेन उच्चरितः, लक्ष्ये च आग्नेयमित्यत्र यः अग्निशब्दः यः कार्यभाग् भवति सः व्यक्तिरूपार्थपरत्वेन प्रकारता विशेषता भेदात् विधिसूत्रे अग्नेर्ढक् इत्यस्मिन् सूत्रे अविधायकात् शब्दात् तस्य अविधेयभूतः प्रयोगस्थः यः शब्दः सः व्यतिरिक्तः वर्तते इति अस्माभिः कल्प्यते। यदि एकेन वाक्येन अस्याः कारिकायाः निष्कर्षं वदामः चेत्
तदा अयमेव निष्कर्षः भवितुं शक्नोति यद् अग्निर्ढक् अथवा राज स्वसुराद्यत् एवं भूतानि यानि सूत्राणि सन्ति तेषु सर्वेषु सूत्रेषु उच्चरितः यः शब्दः तस्मात् शब्दात् प्रयोगस्थः यः शब्दः सः भिन्नः सच भेदः काल्पनिकः सच भेदः प्रक्रिया निर्वाहाय कृतः वर्तते सच भेदः लक्ष्य साधुत्व संपादनाय कृतः वर्तते यतोहि समानान् पूर्विकत्वेन उभयोः समानान् पूर्विकत्वेन तुल्यत्वं प्राप्तमस्ति अथ च अभिधान अभिधेय रूपत्वेन च तुल्यत्वं प्राप्तमस्ति तथापि साधुत्व तथापि लक्ष्य संपादनाय